शनिकवचं नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् परतः प्रशान्तः। ब्रह्म उवाच श्रीणुध्वमुषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं व्रजपञ्चरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरं पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्दौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुञ्चि पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरुममात्मकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पटे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। यय जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कालत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेण्यन्न निर्मितं पुरा द्वादशाष्टामजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः।